433 श्लोक संख्या गरुडो किलन किमा कमपि किल्बिषाविलं कलबिल्लजाल मुषितं तदंतरे निरजीगलन् निजगलाधिसासुरं भवतः प्रपन्नमिव पन्नगेशयः। अयं श्लोकः किं कथयति इत्युक्ते गरुडः किं करोति इत्युक्ते किल्बिषम् आविलं नाम पापैः दूषितं कलबिल्लजालमुषितं दुष्टानां सबराणां जारेषु मध्ये भक्षितं बिल्लसमूहस्य मध्ये स्थितं निजगलात् निरजीगलन् निजगलादिलासुरं निजगलात् इत्युक्ते स्वकण्ठात् ब्राह्मणं निरजीगलन् एवं रूपेण विद्यमानं भगवन्तं एतावत् इलासुरं भवतः प्रपन्नः नाम एतावत् प्रपद्यं कृतवन्तः तेषां तावत् पन्नगेशः पन्नगानाम् ईशः पन्नगः नाम उरगः पन्नगो भोगी इति अमरकोशः पन्नगे शेते इति पन्नगेशः सः परमात्मा निरजीगलते बहिरागतवान् नाम यः तावत् भगवन्तं शरणागतिं करोति तस्य कृते भगवान् स्वयं तं रक्षिष्यति स्वयम् आगत्य रक्षिष्यति इति वदति। गरुडो गिलन् कमपि किल्बिषाविलं कलबिल्लजालमुषितं तदन्तरे निरजीगलन् निजगलाधिलासुरं भवतः प्रपन्नमिव पन्नगेशयः इति अद्भुत पापेन मलिनभूतः दुष्टसबराणां समूहः तेषां संरक्षणाय तन्मध्ये विद्यमान ब्राह्मणः संसारात् शरणागत भक्तानां रक्षणार्थं शेषशायी भगवान् यथा वर्तते तदा इति वर्णयति। अस्तु इदानीं गरुडविषये उक्तं खलु हन्त शकुन्तपुरन्दरस्यास्य स्वच्छन्दविकारावसरेषु अपि अभङ्गुरमेव स्वामिकैङ्कर्यं शकुन्तः इत्युक्ते पक्षिणः पक्षिणां पुरन्दरः नाम इन्द्रः पक्षिषु श्रेष्ठः नाम गरुडः इत्यर्थः अतः पक्षिराजः इति तस्य नाम वर्तते। अतः तस्य शकुन्तपुरन्दरस्य गरुडस्य स्वच्छन्दविकार स्वतन्त्रतेन क्रीडाः समयेषु विष्णोः कैङ्कर्यं निरन्तरं भवति इति वर्णयति। कथं स्वज्येष्ठ प्रेर्य हर्याशितरतध्रीमन् मण्डलस्याच्युताप्यं सन्मार्गं पक्षवादोद्गतधरणिरजः अन्नमेतज्जवेन कल्लोलैरुल्लसद्भिः प्रजलजलनिधेः शालयन् घूर्णदर्पः वेङ्कट्टिण्डीरखण्ड चलमो कुसुमाकुलैः मण्डयति अंडजेन्द्रः। स्वामिन् अयम् अंडजेन्द्रः अंडजः अंडौ अंडे जातः अंडजः पक्षी तेषाम् इन्द्रः नाम राजा गरुडः। स किं कृतवान् पक्षवादोद्गत धरणिरजश्चन्नं स्वपक्षः नाम स्व इरगि इत्युच्यते तेन वातेन ऊर्ध्वङ्गतं पृथिव्याः रजः तेन आच्छादितं किं स्वज्येष्ठ प्रेर्य हर्याशितरथदृढिमन् मण्डलस्थाच्युताप्यं समस्तं पदं स्वज्येष्ठः ज्येष्ठपादकः अरुणः अरुणेन प्रेरणीयाः के भवन्ति हरिः नाम अश्वः अत्र
हरिणा अरुणेन प्रेरिताः ये अश्वाः तैः आशितो रथः अरुणेन जवेन गन्तुं प्रेर्यमाणाः अश्वाः तैः विद्यमान रथः तादृशश्रीमान् कः सूर्यः सूर्यस्य एवं विशेषणं दत्तमस्ति स्वज्येष्ठप्रेर्य हर्याशित रथधृतिमान् इत्युक्ते सूर्यः इत्यर्थः तन्मण्डले तिष्ठति तत्र विद्यमानः अच्युताप्यम् अच्युतः प्राप्यः पश्यन्तु तत्र वयं बहुवारं दासेन उक्तम् आसीत् नाम सूर्यमण्डलमध्यस्थं ध्यायेत् स्वर्णरुचिं हरिं नारायणः सरसिजातनः सन्निविष्टः गैरुरवान् मकरकुण्डलवान् किरीटी हारी तङ्गचक्रधारका निलयाच्युत गोविन्द रक्षमामिति अस्माभिः प्रार्थ्यमानः भगवान् स किं करोति सन्मार्गं किं करोति सन्मार्गम् उत्तम मार्गम् आकाशं पक्षवातोद्गतरणिरजच्छन्नमेतज्जवेन पक्षवातः नाम अस्य गरुडस्य पक्षः तस्य वेगेन चञ्चल जलनिधिः समुद्रः तादृश विद्यमान तत्र समुद्रे वेगेन उड्डयनं यत्कुर्वति कल्लोलैरुल्लसद्भिः कल्लोलं नाम महातरङ्गमित्यर्थः तादृश महातरङ्गैः क्षालयन् क्षालनं नाम स्वस्य क्षालनं नाम स्वस्य स्नानादिरूपेण क्रियमाणं प्रचलजलनिधे क्षालयन् घूर्णदर्पः नाम तत्र विद्यमान समुद्र उदकात् निर्गच्छन्ति प्रेङ्गन् डिण्डीरकण्डच्छलकुसुमकुसलैः मण्डयत्यण्डजेन्द्रः तादृश प्रेङ्गट् डिण्डीरकण्डं डिण्डीरम् इत्युक्ते फेणं नुरै इत्युच्यते नुरकण्डं तेषां चलं व्याजेन कुसुमकुलानि पुष्पवृन्दानि अलङ्कारं करोति नाम पुष्पवृन्दैः गरुडः पक्षिराजः शोभितो वर्तते समुद्रजलात् अत्र कल्पना कर्तव्या समुद्रजलात् बहिरागच्छति यः पेनखण्डः तत् बहुधा वर्तते तद् गरुडस्य उपरि यदा गरुडः जलस्य समुद्रजलस्य मध्ये गच्छति तदानीं तस्य पक्षिवातेन तस्य इरग् माध्यमेन यद् बहिरागतं तत् तत्र गरुडस्य पुष्पवृन्दमिव आसीत् पुष्पाणां समूहः पतितमिव आसीत् इति वर्णयति अवगतं वा அதாவது எந்த கருடன் வந்து இதுல சமுத்திரத்துக்கு நடுவுல போகும்பொழுது அதுல இருக்கக்கூடியதான அலை திவலைகள் நடுவுல ஏற்படக்கூடியதான அந்த நுரைகளானது கருடன் மேல பாடுறது அது பூக்கள்லாம் மேல சொரியிற மாதிரி இருக்கு அப்படின்னு வர்ணிக்கிறார் அடியே அவகதம் சுவாமி यत् पुनरभिध्यायन् पुनः अभिध्यायन् नाम ध्यानं करोति किं यद्वीक्षा धैर्यरक्षां किल पुलकभृतां धावतां दैवतानां सेवा सम्मर्दकाले गिरिशफणिगणात् बिभ्यताम् अभ्यतानीत् सोऽयं गाङ्गेय पृथ्वीधर वरशिखरच्छाय दायादकाय चिन्दं बृन्दं रिभूणां कलयतु कुशलं छान्दसो नः शकुन्तः यद्वीक्षा नाम यत्र एकस्मिन् समये एकस्मिन्नेव समये युगपत् बहूनां जनानां सेवायां भगवत्पूजायां सम्मर्दकाले बहुजनानां समागमकाले गिरिशफणिगणात् बिभ्यतः गिरिशः गिरीशो मृडः इति शिवस्य नामान्तरं फणिगणात् फणि नाम सर्पसमुद्रात् बिभ्यतां पुलकभृतां भयात् रोमाञ्चयुक्ताः एवं
किं करोति इत्युक्ते यद्वीक्षा धैर्यरक्षां नाम यस्य गरुडस्य वीक्षा दर्शनमात्रेण अभ्यतानि विस्तारं करोति इति। किं गाङ्गेय पृथ्वीधरवरशिखरच्चाय दायादकाय गाङ्गेय पृथ्वीधरः नाम सुवर्णपर्वतः भवति मेरुः तत्र सुवर्ण गाङ्गेय पृथ्वीधर वरः वरः नाम श्रेष्ठः उन्नतस्थानम् उच्चस्थानं तत्र उत्तमशृङ्गाणां छाया दायादकायः दायादकायः नाया नाम दायादः नाम भागं यः स्वीकरोति नाम दायादम् इत्युक्ते पङ्गु इत्युच्यते तमिळ् भाषायां सः स्वीकरोति तादृश शरीरः कः एतत् सर्वं गरुडस्य विशेषणं भवति। गाङ्गेय पृथ्वीधरवरशिखरच्चाय दायादकाय सः अयं किं करोति छान्दसः वेदैः प्रति सुवर्णो जिगरुत्मान् इति वेदः कथयति तादृश वेद प्रतिपाद्यः शकुन्तः छान्दसः गरुडः अस्माकं रिपूणां बृन्दं नाम समूहं चिन्तन्ने तद् विनाशयन्ने अस्माकं कुशलं कलयतु अस्माकं मङ्गलं करोतु नाम गरुडस्य वर्णना अत्र वर्णनं कृतमस्ति कविना। एतादृशः यस्य गरुडस्य दर्शनेन अन्ये तत्र सर्पादयः भीत्या पलायमानाः वर्तन्ते तादृशस्य छन्दसः वेदप्रतिपाद्य गरुडस्य गरुडः तावत् नः अस्माकं वृन्दं कुशलं करोतु इति गरुडवर्णनमेव कृतमस्ति। तत्र श्रीरङ्गक्षेत्रे गरुडवर्णनं न कृतं चेत् तत् न समीचीनं। कुतः इत्युक्ते तत्र गरुडसन्निधिः अतीव बृहत् गरुडसन्निधिः वर्तते इति वयं सर्वे जानीमः। तादृशम् अस्तु। नगरूप पुनः सविस्मयम् आश्चर्येण किं करोति नगरूपमुपैति युक्तम् अङ्गीकृतशाकोऽपि सुवर्ण उन्नतोऽपि विनतैक विधेय एष चित्रम् स्थिरमामोदमगान्मथो विपक्षात्। पश्यन्तु अङ्गीकृतशाखः नाम वेदानां ऋग्वेदादिशाखानां यः शाखारूपेण धार्यमाणः उन्नतः उच्चः अपि वर्तते। सुपर्णः नाम सुपर्णोऽसि गरुत्मान् इति सुष्ठु पर्णानि यत्र पक्षाः अत्र इरग् इत्युच्यते तादृश सुपर्णः नगरूपं नगः इत्युक्ते वृक्षस्य मेरुपर्वतरूपं साम्यम् उपैति। अयं गरुडः मेरुपर्वतसदृशः वर्तते इति। तत्र वयं यदा नाच्चियार् कोविल् प्रति गच्छामः तत्र नाच्चियार् कोविल् मध्ये पाषाणगरुडः कल्गरुडन् इति प्रसिद्धः वर्तते। तत्र नव नागैः बद्धः इति अत्र कथा अत्र श्रूयते। तादृशरूपेण विद्यमानः अयं गरुडः युक्तं नगरूपमुपैति युक्तम् अङ्गीकृतं तथापि एषः विनतैकविधेयः विनतासुतः। तत्र अस्माभिः उच्यते खलु गरुडदण्डके नमः पन्नगणद्धाय वैकुण्ठवसवर्धिने श्रुतिसिन्धुसुतोत्पातमतराय गरुत्मदे गरुडमखिलवेदनीढादिरूढं द्विषत्पीठनोत्कण्डिताकुण्डवैकुण्ठपीठि कृतस्कन्दमीडे इत्यत्र तत्र विनतासुतः इति विनतायाः सुतः इति एकम्। अनन्तरं तावत् विनतानाम् एतावत् शिरो अधो विद्यमानाः विनयेन विद्यमानाः तेषां सर्वेषाम् अद्वितीयः विधेयः गरुडः तादृशः। अत्र निगमान्तमहादेशिकाः एकदा तत्र सर्पाणां पाम्बाटी रूपेण एकः सर्पः तस्य पुरतः स्थापितवन्तः तस्य ग्रामस्य अन्ये दुष्टाः। तदानीम् अनेन निगमान्तमहादेशिकेन तावत् गरुडदण्डकं तत्र उक्तं। तत्र गरुडः आगत्य
सर्पम् आनीय गतवान् अनन्तरं तस्य जीवनं भङ्गं भवति इति पुनः आनीतवान् इति कथा वयं जानीमः। अतः तादृश विनतैकविधेयः विनतायाः मात्रं विधेयः नाम एतत् न चित्रं कुतः चित्र आमोदमगात् मधोर्विपक्षात् मधोः वसंत ऋतु मधु नामक दैत्यस्य शत्रुः कः विष्णुः सस्य आमोदम् आनन्दं प्राप्तवान् नाम अयं श्लोकः किं करोति विनतानाम् आज्ञाकारी वर्तते मधु इति दैत्यस्य शत्रुः विष्णुद्वारा विष्णुना आनन्दं आश्चर्येण प्राप्तवान् स्थिरं प्राप्तवान् कः अस्ति अयं गरुडः इति अयमपि श्लोकः गरुडविषये एव वर्तते। अतः सर्वतः पुरीं निरीक्ष्य साञ्जलिबद्धम् इदानीं श्रीरङ्गक्षेत्रं सर्वत्र दृष्ट्वा अयं वदति किम् इत्युक्ते श्रीवल्लभदासेभ्यः श्रीरङ्गक्षेत्रनित्यवासेभ्यः तुडितभवत्रासेभ्यः नमोऽस्तु कृतशिष्यदीविकासेभ्यः। स्वामी एतावत् श्रीवल्लभदासः इत्युक्ते भगवद्विष्णोः दासेभ्यः एवं श्रीरङ्गक्षेत्रे नित्यं ये वासं कुर्वन्ति तेभ्यः एवं त्रुटितभवत्रासेभ्यः भवः नाम संसारः संसारात् ये तावत् सक्षणं कुर्वन्ति तेभ्यः कृतशिष्या दीविकासेभ्यः शिष्याणां बुद्धेः विकासः विविधशास्त्र अध्ययन अध्यापनेन प्रकाशितः तादृशेभ्यः सर्वेभ्यः नमो नमः इति श्रीरङ्गक्षेत्रे विद्यमान भगवद्दासानां श्रीरङ्गक्षेत्रवासिनां संसारात् ये तावत् त्रासं रक्षणं कुर्वन्ति तेभ्यः विविधशास्त्र अध्यापने प्रकाशितेभ्यः सर्वेभ्यः नमो नमः इति अनेते सखे सर्वानेतत् पुरवास्तव्यान् मास्म भवान् नमस्कारशीत् किमर्थं भवान् एतत् पुरविद्यमानानां जनानां नमस्कारं करोतु मास्तु कुतः इत्युक्ते निबिरीसगुणस्तोमैः हरिदासैरलङ्कृते अट्टशूलाः कतिपये पट्टनेऽस्मिन् प्रतिष्ठिताः पश्यन्तु निबिरीशाः निबिरीशः इत्युक्ते अत्यन्त सान्द्राः नाम सौशील्यादि गुणयुक्ताः हरिदासैः सौशील्यादयः समूहः तादृश हरिदासैः हरिदासः इत्युक्ते भगवद्भक्ताः तैः रङ्गक्षेत्र निवासिनो जनाने रङ्गक्षेत्रे ये तावत् निवासं हरिदासैः अलङ्कृते अस्मिन् पट्टने अस्मिन् नगरे श्रीरङ्गक्षेत्रे कतिपय जनाः किं कुर्वन्ति अट्टशूलाः अट्टम् इत्युक्ते अन्नम् इत्यर्थः तत्र श्रीरङ्गक्षेत्रे पत्तुकडै इति उच्यते अन्नविक्रेता अट्टशूलाः प्रतिष्ठिताः वर्तन्ते कतिपये पट्टने अस्मिन् प्रतिष्ठिताः केचन अत्र शिवलोक शिव त्रिशूलधारिणः अपि केचन वर्तन्ते इति कृशाणुर्वर्णयति अनन्तरं निरूप्य सविस्मयम् एतावत्पर्यन्तमस्तु श्वः वदामः अथवा इदानीमेव किञ्चित् उक्त्वा श्रीरङ्गक्षेत्रवर्णनं समापयामि। हेलो मैडम श्रीरङ्गक्षेत्रवर्णनं समापयामि। चक्राभ्यर्थं हविरघगरं शौरिणास्वादितं यत् दत्तं वित्तग्रहणचपटाः खेपि विक्रीणते तं धामश्री मध्यति मधुजिता दीयते सुयमेते नोत्रस्यन्ते धनगणदृशा तच्च विक्रेतुमज्ञाः तम यत् हविः विष्णोः आस्वादितं यत् भक्षणं तत् तावत् तस्मै समर्पितं तद् अगहरणं पापनिवारणं भवति। पश्यन्तु नाम यस्य भगवतः विष्णोः रङ्गनाथस्य आस्वादितं प्रसादितं अगहरं यद् हविः शक्राद्यर्थं शक्राद्यर्थम् इत्युक्ते शक्रः नाम इन्द्रः इन्द्रः अग्निः वरुणः इत्यादीनां समर्पितं हविः
ते किं कुर्वन्ति दत्तं तत् केपि वित्तग्रहणचपलाः विक्रीणेते द्रव्यसम्पादन इच्छया तत् विक्रयणं कुर्वन्ति केपि विक्रीणते तं ते किं कुर्वन्ति इत्युक्ते द्रव्यसम्पादनलोलुपाः सन्तः एवं नेतावता किन्तु मधुजित् नाम मधुं जितवान् कः विष्णुः यद्यपि श्रीमत् युक्तः महालक्ष्मी समेतः स्वीयं वैकुण्ठस्थानं समर्पयति तथापि एते मूर्खाः अल्पेन द्रव्येण वाञ्छया तत् विक्रेतुं न विक्रयणात् न बहिः निर्गमन्ति द्रव्यार्जनैक प्रयोजनाः भवन्ति श्रीरङ्गक्षेत्रे विद्यमानाः केचन विष्णोः प्रसादं स्वीकृत्य तत् विक्रयणं कृत्वा सर्वं कुर्वन्ति इति अत्र एवं विश्वावसुवदति मन्दमते मैवं वाणीः एवं न वदतु कुतः किं निम्न जीर्ण यदि मुकुन्दपदारविन्द द्वन्द्वाभिवन्दनकृतां विगदेकवाचाम् अद्युद्भुतौषध निशेष निषेवकानाम् आपादयेत किमनर्थम् अपत्यसेवा स्वामिन् अस्मिन् रङ्गक्षेत्रे किमस्ति मुकुन्द पदारविन्द द्वन्द्वाभिवन्दनकृतां विष्णोः चरणाभिवन्दनं ये कुर्वन्ति तेषां प्राणिनां सर्वेषां नाम एतावत् अभिवन्दनम् अभिवादनं कुर्वन्ति तेषां प्राणिनां किं किं पापाचरणं न जीर्णेषि तेषां सर्वेषां पापं कुतः नष्टो न भवति कुतः इत्युक्ते अत्यद्भुतौषधविशेषनिषेवकानां नाम सत्व रोगनिवारकत्वरूपेण आश्चर्यवाहः तत्र पानं कुर्वन्ति एतावत् अपत्यसेवा अनर्थं भवति अपत्यसेवा नाम अपत्यभक्षणं तावत् अनर्थं भवति रोगवृद्धिकरं भवति अतः आपादयेत किं तत् किं नाम दृढ भगवद्दासा यदि भवन्ति तर्हि तेषां तावत् एतादृश पापाचरणं दोषाय न भवति सदा भगवच्चिन्तनमेव कुर्वन्तः सन्ति इति तेषां पापं न भवति पुरीं निरीक्ष्य रङ्गधन्यधनङ्गारे कंसारेर्वास्थलेक्षोको किं दृष्टं किमपेक्षेत्रं सप्तप्राकारमेक्षितम् अनंग अरेः अनंगारी नाम मन्मथशत्रुः कः महादेवः कंसारिः विष्णोर्वा स्थानेषु हो कृशाणो श्रीरङ्गक्षेत्र अन्यत् सप्तप्राकारीः वेट्टितं किमपि कुत्रापि दृष्टं वा सप्तप्राकार मध्ये सरसिज मुकुलोद्भासमाने विमाने कावेरी मध्यदेशे मृदुतर पनिराटे भोगपर्यंक भागे निद्रा मुद्राभिरामं कटि निकटसर हासविन्यस्तहस्तं पद्मादाद्रीकराभ्यां परिचित चरणं रंगनाथं भजेहम् इति श्रीभट्टार्यः श्रीरङ्गनाथस्तोत्रे वर्णयति तादृशरूपेण इदं श्रीरङ्गक्षेत्रवर्णनम् अस्माभिः बहु अस्ति श्रीरङ्गक्षेत्रवर्णनं बहु कथितं कविना इति महान् विषयः एतावत्पर्यन्तमस्तु धन्यवादः धन्योऽस्मि स्वामी अवगतं वा